ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ कालभैरवाय नमः। ॐ शशिशेखराय नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ रुद्राय नमः। ॐ भवाय नमः। ॐ शम्भवे नमः। ॐ उमापतये नमः। ॐ शूलपाणये नमः। ॐ पशुपतये नमः। ॐ महेश्वराय नमः। ॐ चन्द्रशेखराय नमः। ॐ गङ्गाधराय नमः। ॐ विरूपाक्षाय नमः। ॐ त्र्यम्बकाय नमः। ॐ हराय नमः। ॐ सर्वाय नमः। ॐ ईशानाय नमः। ॐ हरेशाय नमः। ॐ गिरीशाय नमः। ॐ शमशानवासिने नमः। ॐ भीषणाय नमः। ॐ भूतनाथाय नमः। ॐ योगेश्वराय नमः। ॐ दिगम्बराय नमः। ॐ सदाशिवाय नमः। ॐ विश्वनाथाय नमः। ॐ ओंकारेश्वराय नमः। ॐ भूतभावनाय नमः। ॐ देवदेवाय नमः। ॐ भवान्येशाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कृत्तिवाससे नमः। ॐ गिरिजापतये नमः। ॐ वृषभध्वजाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सर्वेशाय नमः। ॐ विश्वेश्वराय नमः। ॐ चन्द्रमौलये नमः। ॐ नागहाराय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गाय नमः। ॐ कामेश्वराय नमः। ॐ भवान्नाथाय नमः। ॐ कालात्मने नमः। ॐ कालहराय नमः। ॐ कालकालाय नमः। ॐ मृत्युहराय नमः। ॐ मृत्युञ्जयाय नमः। ॐ त्रिपुरारये नमः। ॐ हव्यवाहनाय नमः। ॐ विश्वरूपाय नमः। ॐ विश्वेश्वराय नमः। ॐ उमाधवाय नमः। ॐ जटाधराय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ महाशक्तये नमः। ॐ परात्पराय नमः। ॐ दयानिधये नमः। ॐ सुरेश्वराय नमः। ॐ ब्रह्मवन्द्याय नमः। ॐ सुरार्चिताय नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरुवे नमः। ॐ जगन्नाथाय नमः। ॐ त्रिशूलधारिणे नमः। ॐ वरदाय नमः। ॐ आशुतोषाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सर्वरूपाय नमः। ॐ अनन्ताय नमः। ॐ शङ्कराय नमः। ॐ करुणाकराय नमः। ॐ भूमिपालाय नमः। ॐ त्रिनेत्राय नमः। ॐ नटराजाय नमः। ॐ जगदाधाराय नमः। ॐ जगन्निवासाय नमः। ॐ गिरीश्वराय नमः। ॐ वेदात्मने नमः। ॐ वेदान्तसाराय नमः। ॐ वेदवेद्याय नमः। ॐ शङ्कराय नमः। ॐ सर्वज्ञाय नमः। ॐ परब्रह्मणे नमः। ॐ निर्गुणाय नमः। ॐ निष्कलाय नमः। ॐ निर्मलाय नमः। ॐ शुद्धचित्ताय नमः। ॐ शुभाङ्गाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वदर्शिने नमः। ॐ सर्वेशाय नमः। ॐ सर्वरूपाय नमः। ॐ सर्वेश्वराय नमः। ॐ सर्वमङ्गलाय नमः। ॐ ओंकारमूर्तये नमः। ॐ पराय नमः। ॐ शिवाय नमः। ॐ शान्ताय नमः। ॐ प्रणवात्मने नमः। ॐ परमहंसाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ निराकाराय नमः। ॐ महाकालाय नमः। ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ कालभैरवाय नमः। ॐ शशिशेखराय नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ रुद्राय नमः। ॐ भवाय नमः। ॐ शम्भवे नमः। ॐ उमापतये नमः। ॐ शूलपाणये नमः। ॐ पशुपतये नमः। ॐ महेश्वराय नमः। ॐ चन्द्रशेखराय नमः। ॐ गङ्गाधराय नमः। ॐ विरूपाक्षाय नमः। ॐ त्र्यम्बकाय नमः। ॐ हराय नमः। ॐ सर्वाय नमः। ॐ ईशानाय नमः। ॐ हरेशाय नमः। ॐ गिरीशाय नमः। ॐ शमशानवासिने नमः। ॐ भीषणाय नमः। ॐ भूतनाथाय नमः। ॐ योगेश्वराय नमः। ॐ दिगम्बराय नमः। ॐ सदाशिवाय नमः। ॐ विश्वनाथाय नमः। ॐ ओंकारेश्वराय नमः। ॐ भूतभावनाय नमः। ॐ देवदेवाय नमः। ॐ भवान्येशाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कृत्तिवाससे नमः। ॐ गिरिजापते नमः। ॐ वृषभध्वजाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सर्वेशाय नमः। ॐ विश्वेश्वराय नमः। ॐ चन्द्रमौलये नमः। ॐ नागहाराय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गाय नमः। ॐ कामेश्वराय नमः। ॐ भवान्नाथाय नमः। ॐ कालात्मने नमः। ॐ कालहराय नमः। ॐ कालकालाय नमः। ॐ मृत्युहराय नमः। ॐ मृत्युञ्जयाय नमः। ॐ त्रिपुरारये नमः। ॐ हव्यवाहनाय नमः। ॐ विश्वरूपाय नमः। ॐ विश्वेश्वराय नमः। ॐ उमाधवाय नमः। ॐ जटाधराय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ महाशक्तये नमः। ॐ परात्पराय नमः। ॐ दयानिधये नमः। ॐ सुरेश्वराय नमः। ॐ ब्रह्मवन्द्याय नमः। ॐ सुरार्चिताय नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरुवे नमः। ॐ जगन्नाथाय नमः। ॐ त्रिशूलधारिणे नमः। ॐ वरदाय नमः। ॐ आशुतोषाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सर्वरूपाय नमः। ॐ अनन्ताय नमः। ॐ शङ्कराय नमः। ॐ करुणाकराय नमः। ॐ भूमिपालाय नमः। ॐ त्रिनेत्राय नमः। ॐ नटराजाय नमः। ॐ जगदाधाराय नमः। ॐ जगन्निवासाय नमः। ॐ गिरीश्वराय नमः। ॐ वेदात्मने नमः। ॐ वेदान्तसाराय नमः। ॐ वेदवेद्याय नमः। ॐ शङ्कराय नमः। ॐ सर्वज्ञाय नमः। ॐ परब्रह्मणे नमः। ॐ निर्गुणाय नमः। ॐ निष्कलाय नमः। ॐ निर्मलाय नमः। ॐ शुद्धचित्ताय नमः। ॐ शुभाङ्गाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वदर्शिने नमः। ॐ सर्वेशाय नमः। ॐ सर्वरूपाय नमः। ॐ सर्वेश्वराय नमः। ॐ सर्वमङ्गलाय नमः। ॐ ओंकारमूर्तये नमः। ॐ पराय नमः। ॐ शिवाय नमः। ॐ शान्ताय नमः। ॐ प्रणवात्मने नमः। ॐ परमहंसाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ निराकाराय नमः। ॐ महाकालाय नमः। ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ कालभैरवाय नमः। ॐ शशिशेखराय नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ रुद्राय नमः। ॐ भवाय नमः। ॐ शम्भवे नमः। ॐ उमापतये नमः। ॐ शूलपाणये नमः। ॐ पशुपतये नमः। ॐ महेश्वराय नमः। ॐ चन्द्रशेखराय नमः। ॐ गङ्गाधराय नमः। ॐ विरूपाक्षाय नमः। ॐ त्र्यम्बकाय नमः। ॐ हराय नमः। ॐ सर्वाय नमः। ॐ ईशानाय नमः। ॐ हरेशाय नमः। ॐ गिरीशाय नमः। ॐ शमशानवासिने नमः। ॐ भीषणाय नमः। ॐ भूतनाथाय नमः। ॐ योगेश्वराय नमः। ॐ दिगंबराय नमः। ॐ सदाशिवाय नमः। ॐ विश्वनाथाय नमः। ॐ ओंकारेश्वराय नमः। ॐ भूतभावनाय नमः। ॐ देवदेवाय नमः। ॐ भवान्येशाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कृत्तिवाससे नमः। ॐ गिरिजापते नमः। ॐ वृषभध्वजाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सर्वेशाय नमः। ॐ विश्वेश्वराय नमः। ॐ चन्द्रमौलये नमः। ॐ नागहाराय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गाय नमः। ॐ कामेश्वराय नमः। ॐ भवान्नाथाय नमः। ॐ कालात्मने नमः। ॐ कालहराय नमः। ॐ कालकालाय नमः। ॐ मृत्युहराय नमः। ॐ मृत्युञ्जयाय नमः। ॐ त्रिपुरारये नमः। ॐ हव्यवाहनाय नमः। ॐ विश्वरूपाय नमः। ॐ विश्वेश्वराय नमः। ॐ उमाधवाय नमः। ॐ जटाधराय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ महाशक्तये नमः। ॐ परात्पराय नमः। ॐ दयानिधये नमः। ॐ सुरेश्वराय नमः। ॐ ब्रह्मवन्द्याय नमः। ॐ सुरार्चिताय नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरुवे नमः। ॐ जगन्नाथाय नमः। ॐ त्रिशूलधारिणे नमः। ॐ वरदाय नमः। ॐ आशुतोषाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सर्वरूपाय नमः। ॐ अनन्ताय नमः। ॐ शङ्कराय नमः। ॐ करुणाकराय नमः। ॐ भूमिपालाय नमः। ॐ त्रिनेत्राय नमः। ॐ नटराजाय नमः। ॐ जगदाधाराय नमः। ॐ जगन्निवासाय नमः। ॐ गिरीश्वराय नमः। ॐ वेदात्मने नमः। ॐ वेदान्तसाराय नमः। ॐ वेदवेद्याय नमः। ॐ शङ्कराय नमः। ॐ सर्वज्ञाय नमः। ॐ परब्रह्मणे नमः। ॐ निर्गुणाय नमः। ॐ निष्कलाय नमः। ॐ निर्मलाय नमः। ॐ शुद्धचित्ताय नमः। ॐ शुभाङ्गाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वदर्शिने नमः। ॐ सर्वेशाय नमः। ॐ सर्वरूपाय नमः। ॐ सर्वेश्वराय नमः। ॐ सर्वमङ्गलाय नमः। ॐ ओंकारमूर्तये नमः। ॐ पराय नमः। ॐ शिवाय नमः। ॐ शान्ताय नमः। ॐ प्रणवात्मने नमः। ॐ परमहंसाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ निराकाराय नमः। ॐ महाकालाय नमः। ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ कालभैरवाय नमः। ॐ शशिशेखराय नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ रुद्राय नमः। ॐ भवाय नमः। ॐ शम्भवे नमः। ॐ उमापतये नमः। ॐ शूलपाणये नमः। ॐ पशुपतये नमः। ॐ महेश्वराय नमः। ॐ चन्द्रशेखराय नमः। ॐ गङ्गाधराय नमः। ॐ विरूपाक्षाय नमः। ॐ त्र्यम्बकाय नमः। ॐ हराय नमः। ॐ सर्वाय नमः। ॐ ईशानाय नमः। ॐ हरेशाय नमः। ॐ गिरीशाय नमः। ॐ शमशानवासिने नमः। ॐ भीषणाय नमः। ॐ भूतनाथाय नमः। ॐ योगेश्वराय नमः। ॐ दिगंबराय नमः। ॐ सदाशिवाय नमः। ॐ विश्वनाथाय नमः। ॐ ओंकारेश्वराय नमः। ॐ भूतभावनाय नमः। ॐ देवदेवाय नमः। ॐ भवान्येशाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कृत्तिवाससे नमः। ॐ गिरिजापते नमः। ॐ वृषभध्वजाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सर्वेशाय नमः। ॐ विश्वेश्वराय नमः। ॐ चन्द्रमौलये नमः। ॐ नागहाराय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गाय नमः। ॐ कामेश्वराय नमः। ॐ भवान्नाथाय नमः। ॐ कालात्मने नमः। ॐ कालहराय नमः। ॐ कालकालाय नमः। ॐ मृत्युहराय नमः। ॐ मृत्युञ्जयाय नमः। ॐ त्रिपुरारये नमः। ॐ हव्यवाहनाय नमः। ॐ विश्वरूपाय नमः। ॐ विश्वेश्वराय नमः। ॐ उमाधवाय नमः। ॐ जटाधराय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ महाशक्तये नमः। ॐ परात्पराय नमः। ॐ दयानिधये नमः। ॐ सुरेश्वराय नमः। ॐ ब्रह्मवन्द्याय नमः। ॐ सुरार्चिताय नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरुवे नमः। ॐ जगन्नाथाय नमः। ॐ त्रिशूलधारिणे नमः। ॐ वरदाय नमः। ॐ आशुतोषाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सर्वरूपाय नमः। ॐ अनन्ताय नमः। ॐ शङ्कराय नमः। ॐ करुणाकराय नमः। ॐ भूमिपालाय नमः। ॐ त्रिनेत्राय नमः। ॐ नटराजाय नमः। ॐ जगदाधाराय नमः। ॐ जगन्निवासाय नमः। ॐ गिरीश्वराय नमः। ॐ वेदात्मने नमः। ॐ वेदान्तसाराय नमः। ॐ वेदवेद्याय नमः। ॐ शङ्कराय नमः। ॐ सर्वज्ञाय नमः। ॐ परब्रह्मणे नमः। ॐ निर्गुणाय नमः। ॐ निष्कलाय नमः। ॐ निर्मलाय नमः। ॐ शुद्धचित्ताय नमः। ॐ शुभाङ्गाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वदर्शिने नमः। ॐ सर्वेशाय नमः। ॐ सर्वरूपाय नमः। ॐ सर्वेश्वराय नमः। ॐ सर्वमङ्गलाय नमः। ॐ ओंकारमूर्तये नमः। ॐ पराय नमः। ॐ शिवाय नमः। ॐ शान्ताय नमः। ॐ प्रणवात्मने नमः। ॐ परमहंसाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ निराकाराय नमः। ॐ महाकालाय नमः। ॐ महाकालाय नमः। ॐ कालेश्वराय नमः। ॐ कालभैरवाय नमः। ॐ शशिशेखराय नमः। ॐ नीलकण्ठाय नमः। ॐ त्रिलोचनाय नमः। ॐ रुद्राय नमः। ॐ भवाय नमः। ॐ शम्भवे नमः। ॐ उमापतये नमः। ॐ शूलपाणये नमः। ॐ पशुपतये नमः। ॐ महेश्वराय नमः। ॐ चन्द्रशेखराय नमः। ॐ गङ्गाधराय नमः। ॐ विरूपाक्षाय नमः। ॐ त्र्यम्बकाय नमः। ॐ हराय नमः। ॐ सर्वाय नमः। ॐ ईशानाय नमः। ॐ हरेशाय नमः। ॐ गिरीशाय नमः। ॐ शमशानवासिने नमः। ॐ भीषणाय नमः। ॐ भूतनाथाय नमः। ॐ योगेश्वराय नमः। ॐ दिगम्बराय नमः। ॐ सदाशिवाय नमः। ॐ विश्वनाथाय नमः। ॐ ओंकारेश्वराय नमः। ॐ भूतभावनाय नमः। ॐ देवदेवाय नमः। ॐ भवान्येशाय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ कृत्तिवाससे नमः। ॐ गिरिजापते नमः। ॐ वृषभध्वजाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सर्वेशाय नमः। ॐ विश्वेश्वराय नमः। ॐ चन्द्रमौलये नमः। ॐ नागहाराय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ लिङ्गरूपाय नमः। ॐ ज्योतिर्लिङ्गाय नमः। ॐ कामेश्वराय नमः। ॐ भवान्नाथाय नमः। ॐ कालात्मने नमः। ॐ कालहराय नमः। ॐ कालकालाय नमः। ॐ मृत्युहराय नमः। ॐ मृत्युञ्जयाय नमः। ॐ त्रिपुरारये नमः। ॐ हव्यवाहनाय नमः। ॐ विश्वरूपाय नमः। ॐ विश्वेश्वराय नमः। ॐ उमाधवाय नमः। ॐ जटाधराय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ महाशक्तये नमः। ॐ परात्पराय नमः। ॐ दयानिधये नमः। ॐ सुरेश्वराय नमः। ॐ ब्रह्मवन्द्याय नमः। ॐ सुरार्चिताय नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरुवे नमः। ॐ जगन्नाथाय नमः। ॐ त्रिशूलधारिणे नमः। ॐ वरदाय नमः। ॐ आशुतोषाय नमः। ॐ भक्तवत्सलाय नमः। ॐ सर्वरूपाय नमः। ॐ अनन्ताय नमः। ॐ शङ्कराय नमः। ॐ करुणाकराय नमः। ॐ भूमिपालाय नमः। ॐ त्रिनेत्राय नमः। ॐ नटराजाय नमः। ॐ जगदाधाराय नमः। ॐ जगन्निवासाय नमः। ॐ गिरीश्वराय नमः। ॐ वेदात्मने नमः। ॐ वेदान्तसाराय नमः। ॐ वेदवेद्याय नमः। ॐ शङ्कराय नमः। ॐ सर्वज्ञाय नमः। ॐ परब्रह्मणे नमः। ॐ निर्गुणाय नमः। ॐ निष्कलाय नमः। ॐ निर्मलाय नमः। ॐ शुद्धचित्ताय नमः। ॐ शुभाङ्गाय नमः। ॐ सर्वात्मने नमः। ॐ सर्वदर्शिने नमः। ॐ सर्वेशाय नमः। ॐ सर्वरूपाय नमः। ॐ सर्वेश्वराय नमः। ॐ सर्वमङ्गलाय नमः। ॐ ओंकारमूर्तये नमः। ॐ पराय नमः। ॐ शिवाय नमः। ॐ शान्ताय नमः। ॐ प्रणवात्मने नमः। ॐ परमहंसाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ निराकाराय नमः। ॐ महाकालाय नमः।